भवन्तः किरातार्जुनीय महाकाव्यस्य प्रथम सर्गस्य द्वितीयं श्लोकं यावत् अपठन् अद्य तृतीयस्य श्लोकस्य अवसरः वर्तते। अयं तृतीयः श्लोकः एवं वर्तते। द्विषां विघाताय विधातुमिच्छतो रहस्यनुज्ञामधिगम्य भूभृतः ससौष्ठवोदार्य विशेषशालिनीं विनिश्चितार्थामिति वाचमाददे। अत्र आददे इति क्रियापदं वर्तते। डुदाय धातुः अस्ति, दा धातुः अस्ति, आङ् उपसर्गः वर्तते। तस्य आत्मनेपदे लिट् लकारस्य प्रथम पुरुषस्य एकवचने रूपं वर्तते आददे। गृहीतवान्, स्वीकृतवान्। कः स्वीकृतवान्, कः गृहीतवान्? तस्सः, सः इत्यनेन वनेचरः गृह्यते। तो सः वनेचरः आददे, गृहीतवान्, स्वीकृतवान्। किं स्वीकृतवान्? तर्हि अस्ति वाचं, वचनम् आददे। वाच शब्दः स्त्रीलिङ्गः, द्वितीयायाः एकवचनं वर्तते। तो वाचं वचनम् आददे। भावः वर्तते वनेचरः उक्तवान्। राजानं युधिष्ठिरं प्रति स वनेचरः कथितवान्। स वनेचरः वाचं शब्दम् आददे, गृहीतवान्, प्रयुक्तवान् इत्यर्थः। अत्र वाचम् इत्यस्य विशेषणं वर्तते। वाच शब्दः स्त्रीलिङ्गः वर्तते। तो वाचम् इति द्वितीयान्तं वर्तते। तस्य विशेषणं वर्तते सौष्ठवौदार्य विशेषशालिनीम्। सौष्ठव शब्दस्य अर्थः वर्तते शब्दगतं सामर्थ्यं। शब्दस्य सामर्थ्यं वर्तते अर्थप्रतिपादकत्वं। केचन शब्दाः भवन्ति तथा ये श्रवणमात्रेण विवक्षितम् अर्थं बोधयन्ति। तेषु शब्देषु सौष्ठवं भवति। यथा कश्चित् सूर्यः इति वदति तर्हि झटिति सूर्यस्य बोधः भवति। सूर्यशब्दे सूर्यरूपार्थबोधने सौष्ठवं वर्तते। किन्तु यदि उच्यते कमलबन्धुः, तो कमलबन्धुः इति कथनेन विलम्बतः अर्थस्य बोधः भवति। कमलानां बन्धुः कः वर्तते? तो कमलानि यः विकासयति स सूर्यः। केचन शब्दाः श्रवणमात्रेणैव अर्थं प्रतिपादयन्ति। ते शब्दाः सुष्ठवः भवन्ति। अत्र सुष्ठुभावः सौष्ठवं वर्तते। शब्दगतं सौन्दर्यं, शब्दसामर्थ्यम्। अत्र सुष्ठु शब्दात् अव्ययात् गात्रादित्वात् अञ् प्रत्ययः भवति। सुष्ठु शब्दः अव्यय शब्दः वर्तते।
तस्मात् अय प्रत्ययः भावे क्रियते, अतः सुष्ठु भावः सौष्ठवम्। औदार्यम्, औदार्यं वर्तते अर्थसम्पत्तिः, अर्थगता उदारता भवति। उदारता नामकः गुणः अर्थे भवति। तत्सौष्ठवं च औदार्यं च सौष्ठवौदार्यौ तौ एव विशेषौ सौष्ठवौदार्य विशेषौ ताभ्यां या शालते शोभते सा बानी सौष्ठवौदार्य विशेष शालिनी इति कथ्यते। तो सौष्ठवौदार्य विशेष शालिनीं वाचम आददे। वनेचरस्य वचने सौष्ठवम् अपि आसीत्, औदार्यम् अपि वर्तते। शब्द सामर्थ्यम अपि तस्य अर्थ अस्ति। एवं च औदार्यम अर्थसंपत्तिः, अर्थस्पष्टता वर्तते। यदि दीर्घ समासवन्ती पदानि प्रयुज्यन्ते तत्र शब्दानां परिचये क्लेशः भवति, किंतु पृथक पृथक पदानि यदा प्रयुज्यन्ते तत्र शब्दाः झटिति ज्ञायन्ते। तेषु शब्देषु सौष्ठवं तिष्ठति। एवं सौष्ठवेन औदार्येण च शोभिता या वाक् तां वाचम् आददे उक्तवान्। पुनः कीदृशीं वाचं तो विनिश्चितार्थां, विशेष रूपेण निश्चितः वर्तते अर्थः यस्याः तां विनिश्चितार्थां। वनेचरः तादृशं वाचम् अवोचत्, उक्तवान् यस्यां वाची अर्थः निश्चितः अस्ति। अनेके तादृशानि वाक्यानि प्रयुञ्जते येषां वाक्यानाम् अनेकः अर्थः भवति, अतः श्रोता संदिग्धः भवति कि अत्र कः अर्थः अस्य विवक्षितः वर्तते। तर्हि संदिग्धार्थ प्रतिपादकस्य वाक्यस्य यः प्रयोगः तत्कर्ता पुरुषः सम्यक् न उच्यते। विनिश्चितार्थ प्रतिपादकत्वं वक्तुः गुणः भवति। वाची तादृशः शब्दः प्रयोक्तव्यः यत्र शब्दे अर्थः निश्चितः भवेत्, एकः भवेत्। अतः विनिश्चितार्थां सह वनेचरः सौष्ठवौदार्य विशेषशालिनीं विनिश्चितार्थां इति वाचम् एवं प्रकारेण वाचम् आददे उक्तवान्। किं कृत्वा? तर्हि उपरि वर्तते अधिगम्य, अधि उपसर्गः वर्तते, गम धातुः अस्ति। अधिगम्य इत्यस्य अर्थः अस्ति प्राप्य। किं प्राप्य? तो अनुज्ञां प्राप्य, आदेशं प्राप्य, आदेशं प्राप्य। कस्य? तर्हि उच्यते भूभृतः। भूभृत शब्दस्य अर्थः वर्तते राजा। तो भूभृत शब्देन यत्र युधिष्ठिरः विवक्षितः वर्तते।
तो भूभृतः राज्ञः युधिष्ठिरस्य आज्ञाम् अनुज्ञाम् अधिगम्य कीदृशस्य भूभृतः तर्हि उच्यते इच्छतः अभिलषतः। यह युधिष्ठिरः इच्छति स्म। किं कर्तुम् इच्छतः तो विधातुं कर्तुं वि उपसर्गः धा धातुः तुमुन् प्रत्ययः अस्य अर्थः कर्तुं तो कर्तुम् इच्छतः। किं कर्तुम् इच्छतः तर्हि उच्यते विघाताय विधातुम् इच्छतः। विशिष्टः यः वर्तते घातः विनाशः, तो विनाशाय विधातुम् इच्छतः। यह युधिष्ठिरः विनाशाय व्यापारं कर्तुम् इच्छति स्म। केषां विनाशाय तर्हि अस्ति द्विषां विघाताय। द्विष शब्दः हलन्तः शत्रुवाचकः वर्तते, तर्हि शत्रूणां विघाताय नाशाय विधातुम् इच्छतः व्यापारं कर्तुम् इच्छतः अभिलषतः भूभृतः युधिष्ठिरस्य अनुज्ञाम् आज्ञां रहसि एकांते एकांत प्रदेशे अधिगम्य प्राप्य सह वनेचरः सौष्ठवौ दार्य विशेषशालिनीं विनिश्चितार्थाम् इति वाचम् इति एवं प्रकारां वक्ष्यमाणां वाचम् आ ददे इत्यर्थः वर्तते। विघाताय इत्यत्र वि उपसर्गः हन धातुः अस्ति। तत्र घञ् प्रत्ययः विघातः। विघाताय इति चतुर्थी वर्तते। तुमर्थाच्च भाववचनात् इति सूत्रेण चतुर्थी यत्र अस्ति। भाववचनाश्च इति सूत्रेण तुमुन् प्रत्ययस्य अर्थे घञ् प्रत्ययः अत्र वर्तते। तादर्थ्येपि चतुर्थी संभवति विघाताय विधातुम् इच्छतः इति। एवं वनेचरः किं कृतवान्? पूर्वं युधिष्ठिरस्य समीपे गतवान्। यदा युधिष्ठिरस्य समीपे कश्चित् न आसीत्, एकान्तः आसीत्, तदा स आज्ञां लब्धवान् कि अहं यत् ज्ञात्वा अत्र आगतोऽस्मि तत् वक्तुम् इच्छामि, भवतः आज्ञा अस्ति तर्हि अहं वदामि। एवं आज्ञां लब्धवान्, युधिष्ठिरस्य आज्ञां लब्धवान्। यह युधिष्ठिरः शत्रूणां दुर्योधनादीनां विनाशाय व्यापारं कर्तुम् इच्छति स्म। शत्रु विनाशाय प्रयत्नवान् यः आसीत्, प्रयत्तः यः आसीत्, तस्य आज्ञां गृहीतवान्। तदनन्तरं वाक्यम् उक्तवान्। अत्र भारविः वनेचरस्य वाक्यस्य, वनेचरस्य शब्दस्य वैशिष्ट्यं प्रतिपादयति। वस्तुतः वनेचरस्य वाक्यस्य वैशिष्ट्यं तु अस्त्येव, किन्तु भारवेः वचनस्य, भारवेः वाक्यस्य स्वभावः यत्र वर्णितः, तद् वाक्यं प्रशस्तं स्वीक्रियते यस्य अर्थः निश्चितः भवति। अतः विनिश्चितार्थाम् इति उक्तम्। शब्दे सौष्ठवं भवेत्, शब्दे सामर्थ्यं भवेत्, अर्थबोधकत्वं भवेत्, एवं शब्दे अर्थसम्पत्तिः भवेत्।
शब्दाः तथा विधा भवेयुः येषाम् अर्थः परिपूर्णः भवेत्। तो सौष्ठवम शब्द सामर्थ्यम उच्यते। उदारता या वर्तते, औदार्यं यदस्ति तत् अर्थ संपत्ति ही अस्ति। तो वनेचरस्य वाचि सौष्ठवम अपि आसीत्, औदार्यम अपि आसीत्। तेन ताभ्यां सौष्ठवोदार्याभ्यां वनेचरस्य वाक् शोभितायासीत्। सौष्ठवं च औदार्यं च सौष्ठवौदार्यौ अत्र द्वन्द्व समासः वर्तते। सौष्ठव शब्दः अस्ति, औदार्य शब्दः। तो द्वन्द्व समासे नियमः वर्तते कि अजाद्यदन्तम्, यह शब्दः अकारान्तः भवति, अजादि च भवति, तस्य पूर्वः प्रयोगः कर्तव्यः। अतः औदार्य सौष्ठव इति वक्तव्यम् आसीत्, किन्तु सौष्ठव शब्दस्यैव पूर्व प्रयोगः कृतः। तत् कथं संगच्छते? तर्हि अत्र व्याकरणशास्त्रीयः नियमः उल्लङ्घितः भवति यदि संगतिः नास्ति तदा। किन्तु अत्र विद्वद्भिः मल्लिनाथ प्रभृतिभिः उच्यते यत् पूर्वनिपात प्रकरणं यत् समासे वर्तते तत् अनित्यं वर्तते, यतो हि पाणिनिना लिखितं लक्षणहेतोः क्रियायाः। अत्र लक्षणहेतोः, अत्र हेतु शब्दः घी संज्ञकः वर्तते, तस्य पूर्वः प्रयोगः अपेक्षितः अस्ति। अतः हेतुलक्षणयोः इति वक्तव्यम् आसीत् पाणिनिना, किन्तु हेतु शब्दस्य परः प्रयोगः कृतः। अनेन प्रतीयते यत् पूर्वनिपात प्रकरणम् अनित्यं भवति। काशिकायामपि कथितम् अस्ति कि अयमेव लक्षण हेतोः इति निर्देशः पूर्वनिपात व्यभिचार चिह्नम् अस्ति। अतः औदार्य शब्दस्य पश्चादपि प्रयोगः यः वर्तते सोऽपि व्याकरण दृष्ट्या सम्यग् एव वर्तते। एवं अत्र अन्वयः जातः। सः वनेचरः द्विषां शत्रूणां विघाताय विनाशाय विधातुं व्यापारं कर्तुम् इच्छतः अभिलषतः भूभृतः राज्ञः युधिष्ठिरस्य अनुज्ञाम् आज्ञां रहसि एकान्ते निर्जनस्थाने अधिगम्य प्राप्य सौष्ठवौदार्यविशेषशालिनीं सौष्ठवेन शब्दसामर्थ्येन औदार्येण अर्थसम्पत्त्या च सुशोभितां विनिश्चितः अर्थः यस्याः तां वाक्यं शब्दं वा आददे प्रयुक्तवान्। अत्र कर्तृवाच्यं वर्तते, कर्मवाच्यं किं भविष्यति? तो सः इति कर्ता वर्तते, अतः तेन इति भविष्यति। तो तेन वनेचरेण वाक् आददे, कर्मणि प्रथमा भवति, वाक् अस्ति कर्म, तो वाक् आददे। तो वाक् इति प्रथमा जाता, तर्हि पुनः अत्र तद् विशेषणेपि प्रथमा भविष्यति। तो तेन वनेचरेण सौष्ठवौदार्य विशेषशालिनी विनिश्चितार्था वाक् आददे इति शब्देन सूच्यते। यत् अग्रे यत् वदिष्यति तो वक्ष्यमाणा वाक् परामृश्यते। इस प्रकार तीसरे श्लोक में
वर्णन है कि वनेचर युधिष्ठिर के पास गया, उन्हें प्रणाम किया। जब युधिष्ठिर के पास कोई नहीं थे, अर्जुन आदि कोई नहीं थे, एकांत में बैठे थे युधिष्ठिर, तो उनसे इसने आज्ञा मांगी कि मैं जो कुछ जाना वो आपसे बताना चाहता हूँ। तो जब आज्ञा दे दी युधिष्ठिर ने, युधिष्ठिर स्वयं शत्रुओं के विनाश के लिए प्रयत्नशील थे, तो आज्ञा जब दे दी तो वनेचर कहना प्रारंभ किया। तो वनेचर की वाणी कैसी थी, वनेचर का वाक्य कैसा था, उसके वाक्य का वैशिष्ट्य बता रहे हैं। यहाँ हम वाक्य जब प्रयोग करते हैं तो कभी कहना कुछ चाहते हैं और बोल जाते हैं कुछ, तो वाक्य हमारे विवक्षित अर्थ को नहीं बताता, वो संदिग्ध अर्थ को बताने लगता है। लेकिन वनेचर एक अच्छा वक्ता था, तो इसलिए उसने ऐसा वाक्य का प्रयोग किया जिसका ये एकदम निश्चित अर्थ होता था। युधिष्ठिर जब सुनते थे तो उनको कोई संदेह नहीं होता था, स्पष्ट। तो निश्चित अर्थ, निश्चितार्थकता होना, निश्चित अर्थ का प्रतिपादक होना वाक्य का ये गुण है। दूसरी बात, वाक्य में शब्द ऐसे होने चाहिए जिसमें सौष्ठव हो, सौंदर्य हो। ऐसे शब्द का प्रयोग किया जाए कि जो शब्द अर्थ के प्रतिपादन में समर्थ हो। ऐसे शब्दों का प्रयोग न किया जाए कि जिनसे अर्थ निकालने के लिए श्रोता को क्लिष्ट कल्पना करनी पड़े। अब कहना है सूर्य की प्रभा, तो सूर्यस्य प्रभा कह देंगे, इससे तुरंत स्पष्ट अर्थ हो जाता है। लेकिन कोई कहे कमलिनी कुल बल्लभ की प्रभा, कमलिनी के कुल बने समूह के जो बल्लभ है, पति है सूर्य, उसकी प्रभा, तो इस शब्द में वैसा सामर्थ्य नहीं है, क्लिष्ट कल्पना से अर्थ होता है। तो सौष्ठव थी उसकी वाणी में, और औदार्य भी। औदार्य कहते हैं अर्थ संपत्ति, निरर्थक वाणी का उसने प्रयोग नहीं किया, अर्थवान सब थे, उतने ही वाणी का इसने प्रयोग किया, उतने ही शब्दों का प्रयोग किया कि जो आवश्यक थे। कुछ लोग होता है कि अर्थ थोड़ा सा कहते हैं और शब्द बहुत बोल जाते हैं, तो ऐसा नहीं था। तो यहाँ पर वनेचर की वाणी की विशेषता बताई गई, और इसके द्वारा भारवी ने अपने काव्य की शैली का प्रतिपादन किया कि मेरी भी शैली ऐसी ही है कि मेरे शब्द निश्चित अर्थ को बतलाने वाले होते हैं, उनमें सौष्ठव भी होता है और औदार्य होता है, अर्थ का गांधीर्य होता है। अर्थ संपत्ति माने हुआ अर्थ गौरव, ऐसी बात कहे कि श्रोता सोचने के लिए थोड़े देर के लिए मजबूर हो जाए। तो भारवी की वाणी ऐसी है ही, जैसे हितम मनोहारी च दुर्लभम बच, कितना गंभीर अर्थ इसका है जो आज तक भी सब इसका स्मरण करते हैं। तो गंभीर अर्थ वाली वाक जो है, जिसमें औदार्य भरा हो, अर्थ की संपत्ति हो और सौष्ठव हो, शब्दों में अर्थ बोध कराने की क्षमता हो, तो ऐसी वाणी को कहा। तो अपनी काव्य शैली का भी परिचय इन्होंने यहाँ पर ये दिया। इस प्रकार आपने यहाँ तीसरे श्लोक के विषय में जाना। आपको पूछा जाएगा कि आददे में धातु और रूप बताइए, तो दा धातु लिट लकार है, प्रथम पुरुष एक वचन। भूभृतः का अर्थ क्या है, तो राजा है, राज्ञः। अधिगम्य में कौन धातु कौन प्रत्यय, तो अधि उपसर्ग है, गम धातु है, और त्वा के स्थान में ल्यप प्रत्यय। विघाताय में कौन प्रत्यय है, तो घय प्रत्यय है, हन धातु है। सौष्ठवो दार्य विशेष शालिनी में सौष्ठवो दार्य
में समास कौन है तो द्वंद्व समास है, पुनः कर्मधारय समास है, और उससे सुशोभित होने वाली तो तृतीया तत्पुरुष भी समास है। विनिश्चितार्थाम में कौन समास है तो बहुव्रीहि समास है, क्योंकि निश्चित है अर्थ, विशेष रूपे से निश्चित है अर्थ जिसका, ऐसा उसका अर्थ होगा। तो ये तृतीय श्लोक इसका है। तद्विषां विघाताय विधातुमिच्छतो रहस्यनुज्ञामधिगम्य भूभृतः ससौष्ठवौदार्य विशेषशालिनीं विनिश्चितार्थामिति वाचमाददे।